हरि ओम श्री कृष्ण परब्रह्म नमः। श्रीमद्भगवद्गीता अथ द्वादशोऽध्याय भक्तियोग। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां परिउपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमः। श्रीभगवान उवाच मय्या वेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परिउपेता ते मे युक्ततमामताः। ते प्राप्नुवन्ति मामेव सर्वभूतैः ते रताः। क्लेशोदिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ताः यद्दुःखं देहवद्भिर्वाप्यते एतत् सर्वाणि कर्माणि मयि सन्न्यस्मत्पराः अनन्येन वियोगेन मां ध्यायन्त्वासते। तेषामहं समुद्धत्ता मुक्तिसंसारसागरात् भवामिना चिरात्पार्था मय्या वेशिचेतसाम् मय्येव मना आदत्स्वा मयि बुद्धिन्निवेशय निवशिष्यत् मय्येव अतो वद्धन्न संशयः। मय्येव मनादत्वा मयि बुद्धिन्निवेशय निवशिष्यसि मय्येव अतो उद्धन्न संशयः। अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मामिच्छाप्तं धनञ्जय। अभ्यासेऽपि समर्थोऽसि मत्कर्मपरमो भव मदद्दमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अदैतादपि शक्तोऽसि कर्तुं मध्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यदात्मवान्। श्रेयोहिज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागाच्छान्तिरन्त।